అమరావతిలో బసవతారకం క్యాన్సర్ ఇన్స్టిట్యూట్ శంకుస్థాపన ఘనంగా జరిగింది. తుళ్లూరులో E7 రోడ్డును ఆనుకుని హాస్పిటల్ నిర్మాణానికి చైర్మన్ నందమూరి బాలకృష్ణ దంపతులు శంకుస్థాపన చేశారు. హాస్పిటల్ శంకుస్థాపన పూజా కార్యక్రమాల్లో మంత్రులు సైతం పాల్గొన్నారు. 21 ఎకరాల్లో 500 బెడ్ల కెపాసిటీతో 750 కోట్లతో బసవతారకం క్యాన్సర్ హాస్పిటల్ నిర్మాణం జరగనుంది. आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्रानिवाहपामायतनम् आयतनवान् भवति यो नक्षत्रानामायतनं वेद आयतनवान् भवति आपो वै नक्षत्रानामायतनम् आयतनवान् भवति एवं वेद योगमायतने अथो ये अनुभाषन्तमया गिरिशन्तमिदाशीः नामं रुद्राभितो दीक्षु शिलासमान् भवति एवं वेद योगमायतनं वेद आयतनवान् नारायणपरं ब्रह्मदत्तन्नारायणः परः नारायणपरो ध्यानं नारायणः परः यज्जगिञ्जगत् सर्वं दृश्यते सन्द्रजं शिलाभिस्तुलं पद्यागोचशनिपं तस्यान्ते सुशिरं सुअश्वं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये वह्निशिखानीय व्यवस्थितः नीलतो यदमध्यस्थादित्युल्लेखे वभास्वरा श्रीवारशोकवत्तन्वी वीतावस्वद्यनुपमा अस्याः शिखाय मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिवः स हरिश्चेन्द्र सोऽक्षरः परमस्वराट् यो मां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति एवं वेद यो मामायतनं वेद आयतनवान् भवति अग्निर्वाहवामायतनम् आयन्यो वृष्णिरग्रमे दशरन्मादरं पुनः वितरं च प्रयन् सुवत्तः परो मममन्युना यदवर्त्य सुकल्पमग्ने तत्तव पुनः पुनर्नः सहरय्या निवर्तस्वाग्ने बिम्बस्वधारय विश्वर्षया विश्वदस्परि लेखस्वलेखस्तेन श्री कृष्णपरब्रह्मणे नमः। एते भूमिभारकाः एतेषां भार्गाः एतेषां वैरोगिणाः ब्रह्मकर्मसारः